विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज। शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात्। न नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः। कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज। यदि रुद्रं जपेन्मन्त्रं सर्वपापैर्प्रमुच्यते। रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभा इव तत्क्षणे। तावदेव हि पापानि यावन्न स्मर्यते शिवः। स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि। अशैवा ये भविष्यन्ति ते महापातकालयाः। पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन। पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः। न तिष्ठन्ति हि शैवेषु पातकानि कदाचन। गृह्णैकनिलयः शैवो नाश्रयः पुण्यपापयोः। पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि। ततो यदा यत्र पुण्यं तदा तत्र न पातकम्। मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा। तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे। अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज। शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम्। शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम्। सर्वपापविनिर्मुक्तो भुक्तिं मुक्तिं च विन्दति। शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः। सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम्। शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम्। शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज। कर्मणा मनसा वाचा भवानि रमणं यज। विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज। शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात्। न नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः। कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज। यदि रुद्रं जपेन्मन्त्रं सर्वपापैर्प्रमुच्यते। रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभा इव तत्क्षणे। तावदेव हि पापानि यावन्न स्मर्यते शिवः। स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि। अशैवा ये भविष्यन्ति ते महापातकालयाः। पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन। पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः। न तिष्ठन्ति हि शैवेषु पातकानि कदाचन। गृह्णैकनिलयः शैवो नाश्रयः पुण्यपापयोः। पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि। ततो यदा यत्र पुण्यं तदा तत्र न पातकम्। मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा।
शिवशैव कृतागानि क्षरन्त्येव क्षणे क्षणे अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम् शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम् सर्वपापविनिर्मुक्तो मुक्तिं च विन्दति शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम् शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम् शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज कर्मणा मनसा वाचा भवानी रमणं यज विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात् न नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज यदि रुद्रं जपेन्मन्त्रं सर्वपापैकमुच्यते रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभाइव तत्क्षणे तावदेव हि पापानि यावन्न स्मर्यते शिवः स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि अशैवा ये भविष्यन्ति ते महापातकालयाः पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः न तिष्ठन्ति हि शैवेषु पातकानि कदाचन गृह्णैकनिलयः शैवो नाश्रयः पुण्यपापयोः पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि ततो यदा यत्र पुण्यं तदा तत्र न पातकम् मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम् शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम् सर्वपापविनिर्मुक्तो मुक्तिं च विन्दति शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम् शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम् शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज कर्मणा मनसा वाचा भवानी रमणं यज विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात् न नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज यदि रुद्रं जपेन्मन्त्रं सर्वपापैकमुच्यते रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभाइव तत्क्षणे तावदेव हि पापानि
यावन्न स्मर्यते शिवः स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि अशैवा ये भविष्यन्ति ते महापातकालयाः पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः न तिष्ठन्ति हि शैवेषु पातकानि कदाचन चापा गृह्यैकनिलयः शैवो नाश्रयः पुण्यपापयोः पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि ततो यदा यत्र पुण्यं तदा तत्र न पातकम् मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम् शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम् सर्वपापविनिर्मुक्तो मुक्तिं च विन्दति शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम् शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम् शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज कर्मणा मनसा वाचा भवानि रमणं यज विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात् न नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज यदि रौद्रं जपेन्मन्त्रं सर्वपापैकमुच्यते रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभा इव तत्क्षणे तावदेव हि पापानि यावन्न स्मर्यते शिवः स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि अशैवा ये भविष्यन्ति ते महापातकालयाः पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः न तिष्ठन्ति हि शैवेषु पातकानि कदाचन चापा गृह्यैकनिलयः शैवो नाश्रयः पुण्यपापयोः पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि ततो यदा यत्र पुण्यं तदा तत्र न पातकम् मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम् शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम् सर्वपापविनिर्मुक्तो मुक्तिं च विन्दति शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम् शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम् शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज
भवानिरमणं यज। विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज। शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात्। नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः। कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज। यदि रौद्रं जपेन्मन्त्रं सर्वपापैकमुच्यते। रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभा इव तत्क्षणे। तावदेव हि पापानि यावन्न स्मर्यते शिवः। स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि। अशैवा ये भविष्यन्ति ते महापातकालयाः। पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन। पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः। न तिष्ठन्ति हि शैवेषु पातकानि कदाचन। गृह्णैकनिलयः शैवो नाश्रयः पुण्यपापयोः। पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि। ततो यदा यत्र पुण्यं तदा तत्र न पातकम्। मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा। तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे। अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज। शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम्। शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम्। सर्वपापविनिर्मुक्तो भुक्तिं मुक्तिं च विन्दति। शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः। सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम्। शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम्। शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज। कर्मणा मनसा वाचा भवानिरमणं यज। विभूतिधारणं कृत्वा शिवैकशरणोऽधुना सर्वाखौखनिवृत्त्यर्थं रुद्रमावर्तय द्विज। शिवमान्तसमूहोऽयं रुद्राध्याय शिवात्मकः अतस्तद्रुद्रपाठेन नश्यत्यकुलं क्षणात्। नामैकमपि रुद्रस्य सर्वपापविनाशकम् स्वर्गापवर्गफलदं शैवं जप्तं न संशयः। कृत्वाप्यकुलं नित्यं शिवैकशरणो द्विज। यदि रौद्रं जपेन्मन्त्रं सर्वपापैकमुच्यते। रुद्रस्मरणमात्रेण महापातकोटयः विनश्यन्त्यनलक्रान्ताः शलभा इव तत्क्षणे। तावदेव हि पापानि यावन्न स्मर्यते शिवः। स्मृते शिवे पातकानि विनश्यन्ति बहुन्यपि। अशैवा ये भविष्यन्ति ते महापातकालयाः। पापानि स्वालयं त्यक्त्वा तिष्ठन्ति न कदाचन। पुण्यालयेषु शैवेषु पुण्यान्येव न संशयः। न तिष्ठन्ति हि शैवेषु पातकानि कदाचन। गृह्णैकनिलयः शैवो नाश्रयः पुण्यपापयोः। पुण्यपापाश्रयो नैकस्तेजस्ति निरयोरपि।
ततो यदा यत्र पुण्यं तदा तत्र न पातकम् मृत्कटे सङ्गृहीतस्य जलस्य क्षरणं यथा तथा शैव कृतागानि क्षरन्त्येव क्षणे क्षणे अद्य प्रभृतिभो विप्रशैवो भूत्वा शिवं यज शिवशैव कृता पूजां प्रीत्या गृह्णाति सादरम् शैवो भूत्वा बिल्वपत्रैः पूजयति शङ्करम् सर्वपापविनिर्मुक्तो मुक्तिं च विन्दति शिवलिङ्गार्चनेनैव तुष्टो भवति शङ्करः सन्तुष्टः पार्वतीनाथ प्रयच्छत्येव वाञ्छितम् शैवो भूत्वा महादेवं पूजय श्रद्धान्वहम् शिवपूजां कुरु प्रीत्या पातकेभ्यः भयं त्यज कर्मणा मनसा वाचा भवानी रमणं यज।